श्रीरामा सीतामनोहरा राघवा। श्रीरामा राजेन्द्र राजीवलोचना। श्रीरामा राक्षसवंशविनाशना। श्रीरामपादाम्बुजं नमस्ते सदा। चण्डांशुगोत्रोद्भवाय नमो नमः। चण्डकोदण्डधराय नमो नमः। पण्डितहृत्पुण्डरीकचण्डांशवे खण्डपरशुप्रियाय नमो नमः। रामाय सुग्रीवमित्राय कान्ताय रामाय नित्यमनन्ताय शान्ताय रामाय वेदान्तवेद्याय लोकाभिरामाय रामभद्राय नमो नमः। विश्वोद्भवस्थिति संहारहेतवे विश्वाय विश्वरूपाय नमो नमः। नित्यमनादिगृहस्थाय ते नमो। नित्याय सत्याय शुद्धाय ते नमः। भक्तप्रियाय भगवते रामाय मुक्तिप्रदाय मुकुन्दाय ते नमः।